72 மேளகர்த்தாவும் கார்த்தால இந்த பெருமாளை சேவிக்கணும்னு வருதாம். உத்திஷ்டோத்திஷ்ட கோவிந்த உத்திஷ்ட கருடத்வஜ உத்திஷ்ட கமலாகாந்த த்ரைலோக்கியம் மங்களம் குரு மாதः சமஸ்த ஜகதாம் மதுகைடபாரேः வக்ஷோ விஹாரிணி மனோஹர திவ்யமூர்த்தே ஸ்ரீஸ்வாமினி ஸ்ருதஜனः பிரியதானசீலே ஸ்ரீவேங்கடேஷ தைதே தவ சுப்ரபாதம் தவ சுப்ரபாதமரவிந்தலோச்சனே பவது பிரசன்ன முகச்சந்திரமண்டலே விதிசங்கரேந்திர வனிதாபிரர்ச்சிதே वृषशैलनाथ दयिते दयानिधे अर्त्यादि सप्त ऋषयः समुपास्य सन्ध्याम् आकाश सिन्धु कमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्नाः शेषाद्रिशेखर विभो तव सुप्रभातम् येलालवङ्गघनसार सुगन्धितीर्थं दिव्यं वियत्सरिति हेम घटेषु पूर्णं धृत्वाद्य वैदिकशिखामणय प्रहृष्टाः तिष्ठन्ति वेङ्कटपते तव सुप्रभातं कमलाकुचचूचुककुङ्कुमतो नियतारुणितात्तुलनीलतनु कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते स चतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिल दैवतमौलिमणे शरणागतवत्सलसारनिधे परिपालय मां वृषशैलपते ईशाणां जगतोऽस्य वेङ्कटपते विष्णोः परां प्रेयसीं तत्त्वक्षस्थलनित्यवासरसिकां त्यक्षान्ति संवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं வாத்சல்யாதிகுணோஜ்வலாம் பகவதீம் வந்தே ஜெகன்மாதரம். இந்த திவ்ய தேசத்துக்கு நிகர் யார் உண்டு?